ஸ்ரீபாதுகாசகஸ்ரம் அபிஷேக பத்ததி தொடர்கிறது. ஸ்ரீமான் வேங்கடநாதார்யः கவிதார்க்கிககேசரி வேதாந்தாச்சார்யவரியோ மே சந்நிதத்தாம் சதா ஹிருதி. அத்தியாசிதம் மனுமுகைः अध्यासितं मनुमुखैः क्रमशो नरेन्द्रैः आरोप्य देवि भवतीं तपनीयपीठं राज्याभिषेकमनघं मणिपादरक्षे रामोचितं तव वशं भरतो वितेने स्नेहेन देवि भवतीं विषयेऽभिषिञ्चन् द्विसप्तसङ्ख्य भुवनोदरदीपरेखां जातं रघूत्वः दिवाकरविप्रयोगात् अन्धं तमिश्रमहरत् भरतः प्रजानां हस्तापचेय पुरुषार्थ फलप्रसूतेः मूलं पदावनी मुकुन्दमहीरुहस्त्वं छायाविशेषमदिशत् यदसौ प्रजानाम् आवर्जितैस्त्वयि शुभैरभिकेशतोयैः अह्नाय रामविरहात् परिखिन्नवृत्तेः आश्वासनाय भवति मणिपादरक्षे तीर्थाभिषेकमपदिश्य वसुन्धरायाः चक्रे तदा समुचितं शिशिरोपचारं मालिन्यमाश्रितवती
मालिन्यमाश्रितवती मालिन्यमाश्रितवती मणिपादरक्षे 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 पङ्खेन केकयसुता पङ्केन केकयसुता पङ्केन केकयसुता कलहोत्थितेन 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 शुद्धिं परामधिजगाम शुद्धिं परामधिजगाम शुद्धिं परामधिजगाम वसुन्धरेयं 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 त्वद्धक्षणान्निपतितैः त्वत्थक्षणान्निपतितैः त्वत्थक्षणान्निपतितैः अभिषेकतोयैः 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 आवर्जितं मुनिगणेन आवर्जितं मुनिगणेन आवर्जितं मुनिगणेन जगद्विभूयै जगद्विभूत्यैः जगद्विभूत्यैः तोयं पदावनि तदा तोयं पदावनि तदा तोयं पदावनि तदा त्वयि मन्त्रपूतं त्वयि मन्त्रपूतं त्वयि मन्त्रपूतं मूलावसेकसलिलं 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 निगमद्रुमाणां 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 सापोदगं च समभूत् शापोदकं च समभूत् शापोदकं च समभूत् क्षणदाचराणां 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 विप्रोषिते रघुपतौ विप्रोषिते रघुपतौ विप्रोषिते रघुपतौ भवति यथार्हं भवति यथार्हं भवति यथार्हं मान्ये पदे स्थितिमती मान्ये पदे स्थितिमती मान्ये पदे स्थितिमती अनुवंशजानाम् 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 आत्मन्यतर्वनिपुणैः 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 प्रहितैः प्रजानां प्रहितैः प्रजानां प्रहितैः प्रजानाम् अश्रूण्यभास्यदभिषेक अश्रूण्यपास्यदभिषेक अश्रूण्यपास्यदभिषेक जलप्रवाहैः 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 प्रायो विशोषितरसा प्रायो विशोषितरसा प्रायो विशोषितरसा पतिविप्रयोगात् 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 पर्याकुलीकृतसमुद्र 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 पयोधरागौः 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 अम्बत्वदीयम् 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 अभिषेकपयः पिबन्ति अभिषेकपयः पिबन्ति अभिषेकपयः पिबन्ति धेनुर्बभूव जगताम् धेनुर्बभूव जगतां धेनुर्बभूव जगतां धनधान्यधोक्त्री धनधान्यदोग्ध्री धनधान्यदोग्ध्री वृत्ते यथावत् वृत्ते यथावत् वृत्ते यथावत् अभिषेकविधौ बभासे अभिषेकविधौ बभासे अभिषेकविधौ बभासे पश्चात्तवाम्बभरतेन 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 धृतः किरीटः धृतः किरीटः धृतः किरीटः आकस्मिकस्वकुलविप्लव
आकस्मिकस्वकुलविप्लव आकस्मिकस्वकुलविप्लव शान्तिहर्षात् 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 प्राप्तस्त्विषामिव पतिः प्राप्तस्त्विषामिव पतिः प्राप्तस्त्विषामिव पतिः मणिपादुके त्वां मणिपादुके त्वां मनुवंशपुरोहितेन मनुवंशपुरोहितेन मन्त्रैः मन्त्रैः अभिमन्त्र्य अभिमन्त्र्यत्वयि पादुके प्रयुक्तम् पादुके प्रयुक्तम् अभिषेकजलम् अभिषेकजलं क्षणेन राज्ञां समयामास शमयामास समुत्थितान् प्रतापान् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।